मेरा विषय प्रातिपदिकार अधिकार विमर्श है। इस पे मैं पुनः आ रहा हूँ। भवन्तः जानन्त्येव ज्ञा प्रातिपदिकात् इति एकं विशिष्टं सूत्रं विद्यते। इदं च सूत्रम् अधिकार सूत्रं वर्तते। अस्य सूत्रस्य सूत्रार्थः श्रीमता भट्टोजी दीक्षितेन यन्तात् आवन्तात् प्रातिपदिकाच्च इति आपञ्चम परिसमाप्तेरधिकारः इति सूत्रार्थः कृतः। कथम् अयं सूत्रार्थः कृतः इति विचारः भविष्यति। ततः प्राक् सूत्रार्थ वर्णनेनैव ज्ञायते यत् इदं सूत्रम् अधिकार सूत्रं वर्तते। अधिकारः नाम उत्तरोत्तर संबंधः। अधिकार शास्त्राणां स्वदेशे किंचित प्रयोजनं न भवति। स्वदेशे लक्ष्य संस्कारक वाक्यार्थ बोधम न उत्पादयन्ति अधिकार सूत्राणि, किंतु सोत्तरवर्ती विधि सूत्रैः साकम् एक वाक्यतापन्नत्वेन अधिकार शास्त्राणि लक्ष्य संस्कारक वाक्यार्थ बोधम उत्पादयन्ति। यथा ज्ञाप्रातिपदिकात् इति अधिकार सूत्रम सोत्तरवर्ती स्वौ सु सु औजस अम औत्सस काभ्याम भिस गेभ्याम भ्यस कस्भ्याम भ्यस कश ओस आम गी ओसुक इति अस्मिन् सूत्रे गत्वा तेन सूत्रेण साकम् एक वाक्यता अस्य सूत्रस्य भवति। तदनन्तरं तत्र लक्ष्य संस्कारक वाक्यार्थ बोधं जनयति। स्वदेशे अस्य शास्त्रस्य प्रयोजनं नास्ति किंचित् अधिकार शास्त्रस्य। अयं ज्ञाप्रातिपदिकात् इति सूत्रेण यः अधिकारः क्रियते अस्माभिः सः अधिकारः प्रकृतेः अधिकारः वर्तते। प्रकृत्यधिकारः न तु संज्ञाधिकारः विशेषणाधिकारः इति। इदानीं ज्ञाप्रातिपदिकात् इति एक पदात्मकं सूत्रमस्ति। अत्र समाहार द्वन्द्वः वर्तते। ज्ञीच्च आप्च प्रातिपदिकञ्च एतेषां समाहारः इति ज्ञाप्रातिपदिकानि ज्ञाप्रातिपदिकं तस्मात् ज्ञाप्रातिपदिकात्। सूत्रार्थ प्रसंगे तत्र दीक्षितेन उक्तः यन्तात् आवन्तात् प्रातिपदिकाच्च इति। कथमयमर्थः लब्धः तर्हि वच्मि। गीप इति पदम् आप इति च पदं प्रत्ययबोधकं पदम्। गीप इत्यनेन गीप गीस गीन इति एतेषां त्रयाणां सामान्येन ग्रहणं वर्तते। आप इत्यनेन टाप डाप चाप इति एतेषां प्रत्ययानां सामान्येन ग्रहणं वर्तते। विशेष ग्रहणे किमपि प्रमाणं नास्ति इति दत्तं टीका ग्रंथेषु। अतः गीप इति पदं प्रत्ययबोधकं पदम्, आप इति च पदं प्रत्ययबोधकं पदम्। अत्र एका परिभाषा उपस्थिता भवति।
प्रत्यय ग्रहणे यस्माद् विहितः तदादेः तदन्तस्य ग्रहणमिति अनया परिभाषया अत्र प्रत्ययबोधकात् पदात् तदादिति विशेषबोधकं पदम् उपतिष्ठते। अर्थात गीप इत्यनेन तदादि इत्यस्य उपस्थितिः भवति अनया परिभाषया। तदनन्तरम् उपस्थित तदादौ प्रत्ययबोधकं यद् गीप पदम् आप पदम् आप इति तत्र विशेषणं भवति प्रत्ययबोधकं पदम्। तथा च येन विधिस्तदन्तस्य इति सूत्रेण तदन्त विधिः जायते विशेषणं तदन्तस्य संज्ञा। अतः गीप इत्यस्य अर्थः भवति ज्ञन्त तदादिः। आप इत्यस्य अर्थः भवति आबन्त तदादिः। तदन्त विधि प्रसंगे महनीयं व्याख्यानम् अत्र अस्यां व्याख्यानमालायाम् अस्माकं गुरुचरणैः दत्तं वर्तते। अतः तस्मिन् विषये तादृशं वक्तव्यम् अत्र नास्ति। केवलं सूत्रार्थ प्रसंगे एव मया अत्र उक्तं यत् प्रत्यय ग्रहणे यस्माद् विहितः तदन्तस्य ग्रहणम् इति अनया परिभाषया अत्र ज्ञाप इति पदात् गीप आप इति प्रत्ययबोधकात् पदात् तदादेः इत्यस्य उपस्थितिः। उपस्थित तदादौ प्रत्ययबोधकं पदं तत्र विशेषणं भवति। विशेषणानन्तरं तत्र येन विधिस्तदन्तस्य इत्यनेन तदन्त विधि भवति। इयमेव प्रक्रिया सर्वत्र। प्रातिपदिक पदं तु संज्ञाबोधकं भवन्तः जानन्ति एव। प्रातिपदिक संज्ञा भवति अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इत्यनेन अथ च कृतध्य समासाश्च इत्यनेन। अर्थात ज्ञन्त तदादिः आबन्त तदादिः प्रातिपदिकाच्च इत्यस्य आपञ्चम परिसमाप्तेः अधिकारः इति उक्तम् मूले। आपञ्चम परिसमाप्तेः अधिकारः अस्मिन् विषये तत्र लक्ष्मी टीकायां दत्तं वर्तते। कथम अस्य सूत्रस्य आपञ्चम परिसमाप्तेः अधिकारः। तत्र प्रमाणं दत्तम्। एकं सूत्रं विद्यते परश्च इति। परश्च इति सूत्रस्य पंचम अध्याय पर्यन्तम् अधिकारः। तत्र परशब्दः भवन्तः जानन्त्येव अवध्यंसे नित्य साकांक्षः वर्तते। परशब्दः पूर्वशब्दः उत्तरशब्दः इमे शब्दाः अवध्यंसे नित्य साकांक्षाः विद्यन्ते। तर्हि परशब्देन तत्र परशब्देन तत्र अधिकारः परश्च इति सूत्रेण पंचम अध्याय पर्यन्तम् अधिकारः इति बोधितः परश्च इति सूत्रेण। तत्र परशब्देन परशब्दस्य अवध्यंसे नित्यसाकांक्षत्वेन अवधित्वेन ज्ञाप्रातिपदिकात् इति सूत्रं तत्र उपस्थितं भवति। अतः इदमपि सूत्रं पंचम अध्याय पर्यन्तं गच्छति। अर्थात अस्य सूत्रस्यापि अधिकारः पंचमाध्याय पर्यन्तं वर्तते इति एकः प्रकारः दत्तः। अस्य सूत्रस्य आपञ्चम परिसमाप्तेः अधिकारः इति अर्थः उक्तः कौमुद्यां ज्ञाप्रातिपदिकात् इत्यस्य आपञ्चम परिसमाप्तेः अधिकारः। तत् प्रमाणं दत्तं। परश्च इति शास्त्रस्यापि आपञ्चम परिसमाप्तेः अधिकारः। अतः तत्र परशब्दस्य अवध्यंसे नित्यसाकांक्षत्वेन अवध्यंसस्य आकांक्षा
अवध्यंसस्य आकांक्षा निवृत्त्यर्थम इदं सूत्रम तत्र गच्छति इति कृत्वा अस्य शास्त्रस्यापि पंचम अध्याय पर्यन्तम अधिकारः। अस्मिन् विषये इदमेव अंशं स्वीकृत्य अमुमेव अंशं स्वीकृत्य तत्र नागेशेन एकः प्रश्नः उत्थापितः, प्रातिपदिकाधिकारः व्यर्थः। कुतः? परश्च इत्यनेनैव प्रकृतेः आक्षेपः संभवति। परश्च इत्यनेनैव प्रकृतेः आक्षेपः संभवति। तत्र प्रकृतिबोधनाय ज्ञाप्रातिपदिकात् इत्यस्य अधिकारः व्यर्थः, न आवश्यकः। यतोहि स्वौजसमौट् इति सूत्रे प्रत्ययः परश्च अनयोः सूत्रयोः सम्बन्धः भवति। तत्र परशब्देन परशब्दः अवध्यंसे यदि नित्यसाकाङ्क्षः तस्मात् परशब्दात् प्रकृतेः आक्षेपः स्यात्। प्रकृतेः आक्षेपः स्यात् तदा प्रकृतिबोधनाय पुनः ज्ञाप्रातिपदिकात् इति सूत्रस्थः प्रातिपदिक इत्यंशस्य का आवश्यकता? प्रातिपदिकाधिकारः व्यर्थः, नावश्यकः इति प्रश्नः कृतः। तदा वच्मि अत्र अस्मिन् प्रसंगे प्रातिपदिकाधिकारस्य वैयर्थ्य प्रसंगे अत्यन्तं सम्यक्तया काशिकावृत्तेः यद् व्याख्यानं वर्तते पदमंजरी इत्यात्मकं तत्र उक्तम् अस्ति। भाष्येऽपि सप्रमाणम् उक्तं वर्तते। नागेशेनापि भाष्यमेव अवलम्ब्य शेखरे व्याख्या कृता वर्तते। तत्र यदि अस्माभिः प्रातिपदिकाधिकारः न क्रियते, न स्वीक्रियते च, प्रातिपदिकाधिकारः अस्माभिः न क्रियते, तदा किं भवति? ग्यन्त आबन्त प्रातिपदिकात् व्यतिरिक्ता या प्रकृति तया प्रकृत्यापि प्रत्ययानाम् उत्पत्तिः स्यात्। इदानीं विचारयामः, प्राग्यन्त तदादि आबन्त तदादि अथ च प्रातिपदिकात्मिका या प्रकृति तया व्यतिरिक्ताः प्रकृतयः वर्तन्ते न वा? वर्तन्ते। प्रातिपदिकात् व्यतिरिक्ता प्रकृति धातु रूपा प्रकृति, प्रातिपदिकात् व्यतिरिक्ता प्रकृति तिगंत रूपा प्रकृति, प्रातिपदिकात् व्यतिरिक्ता प्रकृति वाक्यात्मिका प्रकृति, प्रातिपदिकात् व्यतिरिक्ता प्रकृति शुभंतात्मिका प्रकृति। चतुर्धा प्रकृति वर्तते प्रातिपदिकात् व्यतिरिक्ता। प्रातिपदिकम् उद्दिश्य जायमानाः प्रत्ययाः चतुर्धाः सन्ति। तत्र भवन्तः जानन्ति एव स्वादि प्रत्ययाः, स्वादि प्रत्ययाः, टाबादि प्रत्ययाः, अणादि प्रत्ययाः, स्वार्थिक कनादि प्रत्ययाः। अर्थात प्रातिपदिकम् उद्दिश्य चत्वारः प्रत्ययाः भवन्ति। स्वादयः, स्त्रीत्व विवक्षायां टाबादयः, अथ च अपत्यादिषु अर्थेषु अणादयः एवं स्वार्थिक कन्नादयः। यदि प्रातिपदिकाधिकारः अस्माभिः न क्रियते तदा इमे प्रत्ययाः
धातुभ्यः स्यात् स्युः। इमे प्रत्ययाः धातुभ्यः स्युः। इमे प्रत्ययाः तिङन्तेभ्यः अपि उत्पद्यन्ते। इमे प्रत्ययाः वाक्यादपि कदाचित् उत्पद्यन्ते। इमे प्रत्ययाः सुबन्तादपि कदाचित् उत्पद्यन्ते। अतः प्रातिपदिकाधिकारः आवश्यकः इति पक्षः तत्र पदमञ्जर्यां महाभाष्ये उपस्थापितः। कथम? यदि किंतु पूर्व पक्षः उपस्थापितः प्रातिपदिकाधिकारः नावश्यकः इति उपस्थापनं कृतं। तदनन्तरं दोषदानं कृतं भाष्ये पदमञ्जर्यां च। यदि प्रातिपदिकाधिकारः न स्यात् तर्हि एताभ्यः प्रकृतिभ्यः तत्र प्रत्ययाः इमे प्रत्ययाः उत्पद्यन्ते इति दोषदानं कृतं। तदनन्तरं पुनः एताभ्यः प्रकृतिभ्यः प्रत्योत्पत्ति भवितुं नार्हति इति कृत्वा प्रातिपदिकाधिकारस्य वैयर्थ्यं प्रतिपादितम्। पुनः प्रातिपदिकाधिकारस्य आवश्यकत्वम् अपि विहितम्। इदानीं क्रमशः वयं पश्यामः प्रातिपदिकाधिकारः आवश्यकः न वा। यदि प्रातिपदिकात् व्यतिरिक्तात् प्रकृतिभ्यः धातु तिङन्त वाक्य सुबन्तात्मिकाभ्यः प्रकृतिभ्यः यदि प्रत्योत्पत्ति न भवति चेत् तदा प्रातिपदिकाधिकारो व्यर्थः। यदि स्वादि प्रत्ययानाम् उत्पत्तिः धातुभ्यः अपि स्यात् तदा तु प्रातिपदिकाधिकारः आवश्यकः इति। तदा उच्यते धातुतः स्वादयः प्रत्ययाः भवितुं नार्हन्ति। कुतः? यतोहि स्वादि प्रत्ययानाम् उत्पत्तौ तत्र संख्या अपि निमित्तं वर्तते। यतोहि स्वौजसमौच्छष्टाभ्यां भिसकेभ्यां भ्यसकसिभ्यां भ्यसकस्योसां गीयो सुप् इति सूत्रस्य द्वयकयोर्द्वचनैकवचने बहुषु बहुवचनम् इत्यादि सूत्रैः साकम् एकवाक्यता भवति। तत्र कर्मणि द्वितीया इत्यादि सूत्राणामपि एकवाक्यता भवति। अतः स्वादि प्रत्ययाः यदा उत्पद्यन्ते तदा संख्यायाः तत्र प्रतीतिः भवति। संख्या बोधनार्थं स्वादि प्रत्ययाः आगच्छन्ति। धातुतः स्वादि प्रत्ययाः न उत्पत्स्यन्ति यतोहि तत्र धातौ संख्यायाः प्रतीतिः न भवति, संख्यायाः अन्वयः न भवति। अतएव उक्तं वर्तते असत्वभूतो भावश्च तिङ्पदैः अभिधीयते। तत्र तिङ्पदैः इत्यस्य व्याख्यानं वर्तते तिङ् प्रकृतिभिः असत्वभूता क्रिया धातुतः प्रतिपाद्यते। अतः तस्यां क्रियायाम् अथवा तस्मिन् धात्वर्थे संख्यायाः अन्वयः भवितुं नार्हति इति कृत्वा तत्र स्वादयः प्रत्ययाः न भविष्यन्ति इति समाधानं दत्तम्। अतः धातुतः स्वादयः प्रत्ययाः नैव आगमिष्यन्ति यतोहि तत्र संख्यायाः प्रतीतिः न भवति। धातुतः या संख्या भासते सा संख्या कर्तृ प्रत्यय स्थले कर्तृगता भवति, कर्म प्रत्यय स्थले कर्मगता च। अतः धात्वर्थ क्रियायां कदापि संख्यायाः अन्वयः न भवति। अतएव उक्तं वाक्यपदीयेऽपि यावत् सिद्धम् असिद्धं वा साध्यत्वेनाभिधीयते इति। यावत् सिद्धम् असिद्धं वा साध्यत्वेनाभिधीयते आश्रित क्रम रूपत्वात् सा क्रिया विधीयते।
साध्यत्वेन प्रतीतिः भवति सर्वत्र। धातुतः साध्यत्वेन प्रतीतिः भवति। साध्यत्वमेव असत्त्वभूतत्वम्। असत्त्वभूते असत्त्वभूतार्थे तत्र संख्यायाः अन्वयः भवितुं नार्हति इति कृत्वा तत्र धातुतः स्वादयः न उत्पद्यन्ते। अतः प्रातिपदिकाधिकारः नावश्यकः। प्रातिपदिकाधिकारः व्यर्थः। या आपत्ति दत्ता यत प्रातिपदिकात् व्यतिरिक्ता चतुर्धा प्रकृतिः वर्तते ताभ्यः प्रकृतिभ्यः स्वादयः मा भुवन् इत्येतदर्थं प्रातिपदिकाधिकारः सा आपत्ति तु न सम्यक्। धातुतः स्वादीनाम् उत्पत्तिः भवितुं नार्हति। अस्तु, तत्र धातुतः तावादीनाम् उत्पत्तिः स्यात्। यथा कथ धातुः अदन्तः वर्तते, अस्मात् धातोः स्त्रीत्व विवक्षायां तावादीनाम् उत्पत्तिः स्यात्। तदापि उक्तं नैव। धात्वर्थ क्रियायां स्त्रीत्वार्थस्य योगः न भवितुमर्हति। अजाद्यतश्चाप् इत्यादि सूत्रैः यत् तावादि प्रत्ययाः ये तावादि प्रत्ययाः विधीयन्ते ते स्त्रीत्व विवक्षायां भवन्ति। अजादीनाम् अकारान्तस्य च वाच्यं यत् स्त्रीत्वं तत्र द्योत्ते टाप् स्यात्। धातुतः स्त्रीत्वार्थस्य भानं न भवति इति कृत्वा तावादयः प्रत्ययाः अपि न धातुतः आगमिष्यन्ति। अतः प्रातिपदिकाधिकारो नावश्यकः। धातुतः तावादि प्रत्यय व्यावृत्त्यर्थं प्रातिपदिकाधिकारो नावश्यकः इति। तदा अस्तु नावश्यकः। प्रातिपदिकम् उद्दिश्य अणादयः प्रत्ययाः भवन्ति अपत्यादिषु अर्थेषु। तदर्थं प्रातिपदिकाधिकारः आवश्यकः अन्यथा धातुतः अणादयः प्रत्ययाः भविष्यन्ति नैव भविष्यन्ति। अणादि प्रत्यय विधायकेषु सूत्रेषु तत्र विभक्त्यन्त निर्देशः वर्तते। तस्यापत्यं तस्इति षष्ठ्यन्त विभक्त्यन्त निर्देशः, तस्य समूहः, तत्र भवः इत्यादि तद्धित प्रत्यय विधायकेषु सूत्रेषु तत्र विभक्त्यन्त निर्देशः वर्तते इति कृत्वा धातुतः अणादि प्रत्ययाः तद्धित प्रत्ययाः भवितुं नार्हन्ति। यतोहि पूर्वं तत्र अपत्यादिभिः योगः एव न भवति। धात्वर्थेन साकम् अपत्यादिसह अपत्याद्यर्थैः सह योगो धात्वर्थस्य अपत्याद्यर्थैः साकं योगः एव न भवति इति कृत्वा इमे प्रत्ययाः न भवन्ति। अथ च तत्र तस्मिन् सूत्रे विभक्त्यन्त निर्देशः अपि वर्तते। तस्यापत्यम् अस्मिन् सूत्रे तस्य इति षष्ठ्यन्त विभक्तेः निर्देशः। षष्ठ्यन्तात् प्रथमोच्चरित षष्ठ्यन्त समर्थात् अपत्ये अर्थे प्रत्ययाः भवन्ति। षष्ठ्यन्त समर्थात् धातुः षष्ठ्यन्तं नास्ति, धातुः न षष्ठ्यन्त इति। अतः धातुतः अणादयः ये तद्धित प्रत्ययाः तेपि न प्राप्नुवन्ति। अतः तदर्थं तत्र प्रातिपदिकाधिकारः न आवश्यकः इति। पुनः स्वार्थिक प्रत्ययाः ये कणादयः वर्तन्ते ते धातुतः स्युः इत्येतदर्थं प्रातिपदिकाधिकारः आवश्यकः यदि कोऽपि कथयति तन्न समीचीनम्। यतोहि धातुतः कणादयः अपि प्रत्ययाः स्वार्थिक प्रत्ययाः न भविष्यन्ति। यतोहि तत्र कणादि प्रत्यय विधायकेषु सूत्रेषु अपि विशेष निर्देशः वर्तते। यथा
यावादिभ्यः कन् प्रज्ञादिभ्यो अण् इत्यादि। तत्र विशेष निर्देशः वर्तते, विशेष निर्देशः वर्तते यावादिभ्यः कन् इति। विशेष प्रकृति विशेष विशेष प्रातिपदिकात् प्रातिपदिक विशेषम उच्चार्य तत्र विधानं वर्तते। विशेष विहितत्व ग्रहणवत् प्रातिपदिकत्वं तत्र वर्तते। प्रातिपदिकानां तत्र ग्रहणं वर्तते। यावादिगण पठितेभ्यः शब्देभ्यः एव कन् प्रत्ययः भवति। तत्र धातोः पाठः नास्ति। अतः धातुतः कनादि प्रत्ययाः अपि न प्राप्नुवन्ति इति कृत्वा प्रातिपदिकाधिकारः धातोः कनादि प्रत्यय व्यावृत्त्यर्थं नावश्यकः इति कृत्वा। अस्तु तर्हि तिङन्तात् स्युः। तिङन्तात् स्वादयः भविष्यन्ति, तिङन्तादपि स्वादयः न भविष्यन्ति। यतोहि तिङन्तस्थलेपि किं भवति, तिङन्तेन अस्माकं मते क्रिया मुख्य विशेषकः शाब्दबोधः भवति। क्रियायाः प्राधान्येन भानं भवति। अतः धावति गच्छति इत्यादि तिङन्तेभ्यः अपि स्वादि प्रत्ययाः न आगमिष्यन्ति संख्याभावात्। इदमेव समाधानं। धातुतः स्वादि प्रत्ययाः न आगमिष्यन्ति संख्याभावात् अथ च तिङाम् अपवादत्वात् इत्यपि समाधानं दत्तं नागेशेन। तिङ प्रत्ययाः अपवाद बाधकाः भविष्यन्ति स्वादि प्रत्ययानां। ते विशेष विहिताः धातोः इति अधिकारे एव तिङ प्रत्ययाः तिप्तस् इत्यादि सूत्रेण विहिताः वर्तन्ते। अतः अपवादत्वात् तत्र स्वादि प्रत्ययानां बाधकाः भवन्ति। ते तिङ प्रत्ययाः धातुतः तिङन्तेभ्यः स्वादि प्रत्ययानाम् उत्पत्तिः कुतः न भवति, तत्र संख्याभावात् इति शेखरे प्रदत्तं। संख्याभावात् नाम तिङन्तस्थले तिङन्तस्थलेपि तिङन्तात् प्राधान्येन क्रियायाः एव भानं भवति भो। अतः तस्यां क्रियायां संख्यायाः अन्वयस्य आकांक्षा न वर्तते। क्रियायां सर्वदा साधनाकांक्षा एव वर्तते। सर्वदा क्रिया साधनं महती नेटवर्क समस्या विद्यते यत्र। अतः तिङन्तेभ्यः अपि स्वादयः न आगमिष्यन्ति। अतः तदर्थं प्रातिपदिकाधिकारः न आवश्यकः। तिङन्तेभ्यः यथा स्वादयः न आगमिष्यन्ति तथैव स्त्री प्रत्ययाः टावादयः अपि न आगमिष्यन्ति। तत्रापि स्त्रीत्वार्थेन सह सम्बन्धः न भवति तिङन्तस्य। अतः टावादयः प्रत्ययाः अपि न आगच्छन्ति। तिङन्तात् अणादयः प्रत्ययाः तदित प्रत्ययाः आगमिष्यन्ति न वा इत्यत्र प्रमाणं दत्तं तत्र शेखरे। यदि सामान्येन तिङन्तात् अपत्यादिषु अर्थेषु अणादयः प्रत्ययाः प्राप्ताः भवन्ति चेत् तदा अतिसायने तव विष्ठनौ एकं सूत्रं विद्यते। तस्य सूत्रस्य अर्थः वर्तते अतिशय विशिष्टार्थ स्वार्थे तव मिष्ठनौ अस्तः। अतिशय विशिष्टार्थ स्वार्थे प्रातिपदिकात् तव विष्ठनौ अस्तः। अतिशय विशिष्टार्थ स्वार्थे इमौ प्रत्ययौ भवतः। अनेनैव सूत्रेण तिङन्तस्थलेपि कार्यं स्यात्। यथा अतिशयेन अयं पटुः इति पटुतमः प्रयोगः भवति तत्र, तथैव अत्रापि सर्वे इमे पचन्ति अयम् येषाम् अतिशयेन पचति इति
पचति तमाम इत्यादि प्रयोगाः भवितुम् अर्हन्ति अनेनैव शास्त्रेण। अतिसायने तमविष्ठनौ अनेनैव सूत्रेण तिङन्तादपि तमप प्रत्ययः स्यात्। तत्र भिन्नमेकं सूत्रं निर्मितं तिङन्तात् तमप प्रत्यय उत्पत्त्यर्थं तिङश्च इति। तच्च सूत्रं तिङन्तात् अतिशय अर्थे तिङन्तात् अतिशय द्योतनाय तमप प्रत्ययः तमप प्रत्ययं करोति तच्च सूत्रम्। किमर्थम् आवश्यकम्? यदि सामान्येन तिङन्तात् अनादयः तद्धित प्रत्ययाः यदि भविष्यन्ति तर्हि तमपि प्रत्ययः स्यात्। अतिरिक्तं सूत्रं पाणिनिना किमर्थं निर्मितं? तदेव सूत्रं व्यर्थीभूय ज्ञापयति यत् तिङन्तेभ्यः तमवतिरिक्त तद्धित प्रत्ययाः न भवन्ति। अतः तिङन्तात् अनादयः प्रत्ययाः तद्धित प्रत्ययाः नैव उत्पद्यन्ते। तदर्थं प्रातिपदिकाधिकारः न आवश्यकः। तिङन्तात् स्वार्थिकाः प्रत्ययाः अपि नैव भविष्यन्ति। यतोहि यत् समाधानं धातुस्थले तदेव समाधानम् अत्रापि। धातुस्थले यत् समाधानं दत्तं, यतोहि स्वार्थिक प्रत्यये स्थले तत्तद्विधि सूत्रेषु तत्र प्रातिपदिक विशेषस्य ग्रहणं वर्तते। यावादिभ्याकन् प्रज्ञादिभ्येवण तत्र तिङन्तानां पाठः नास्ति इति कृत्वा तिङन्तेभ्यः इमे प्रत्ययाः स्वार्थिक प्रत्ययाः नैव भवितुम् अर्हन्ति इति कृत्वा नैव प्रातिपदिकाधिकारस्य आवश्यकता। धात्वात्मिका या प्रकृति अथ च तिङन्तात्मिका या प्रकृति उभाभ्यामपि प्रकृतिभ्यां स्वादि ताबादि अनादि स्वार्थिक कनादि प्रत्ययानां यदि प्राप्तिः एव नास्ति तर्हि किमर्थम् अयं प्रातिपदिकाधिकारः कृतः? तदा वच्मि अहम् वाक्यादपि सुबन्तादपि एतादृशमेव समाधानं तत्र प्रत्ययानाम् अनुत्पत्ति प्रतिपादनाय वर्तते। तस्मिन् विषये अधिकं न वक्तव्यम्। अन्यथा प्रातिपदिकाधिकारः किमर्थम् आवश्यकः इति विषये चर्चा एव न स्यात्। प्रातिपदिकाधिकारः व्यर्थः इयमेव चर्चा भवेत्, इयमेव चर्चा चलति। अतः प्रातिपदिकाधिकारः किमर्थम् आवश्यकः इति विषये पूर्वं भाष्ये किमुक्तम् इति अहमत्र वच्मि। तदनन्तरं नागेशेन च केन प्रकारेण भाष्याशयः प्रकटीकृतः इत्यपि कथयामि। भगवता भाष्यकारेण प्रातिपदिकाधिकारस्य वैयर्थ्य प्रसंगे एकं समाधानवार्तिकं तत्रोक्तं। वृद्धा वृद्ध अवर्ण स्वर द्वयज लक्षण प्रत्यय विधौ संप्रत्ययार्थं प्रातिपदिकाधिकारः आवश्यकः। कः अर्थः? यदि वयं प्रातिपदिकाधिकारं न कुर्मः तदा वृद्ध अवृद्ध अवर्ण स्वर
द्वयज निमित्तक यत् प्रत्यय विधिः द्वयज निमित्तकम यत् प्रत्यय विधानम तत्र प्राति समर्थ सुबंत विशेषणत्वापत्तिः स्यात्। अर्थात इमे वृद्धादयः सुबन्तस्य विशेषणानि स्युः इति आपत्तिः। सुबन्तस्य विशेषणानि मा भुवन् अपितु प्रातिपदिकस्यैव विशेषणानि स्युः इत्येतदर्थं प्रातिपदिकाधिकारः आवश्यकः। यथा अत्र पश्यामः, एकं सूत्रमस्ति वृद्ध निमित्तकं सूत्रम्। उदीचां वृद्धादगोत्रात् अनेन सूत्रेण फिय प्रत्ययः क्रियते। अस्य सूत्रस्य कः अर्थः? यदि प्रातिपदिकाधिकारः न स्यात् तदा इति उदीचां वृद्धादगोत्रात् इति सूत्रस्थं यत् वृद्धपदं तत् वृद्धपदं सुबन्तस्य विशेषणं स्यात्, न तु तेन दोषः स्यात्, न तु प्रातिपदिकस्य। कः अर्थः स्यात्? इदानीं कः अर्थः भवति? वृद्ध यत् यः वृद्धसंज्ञकः अस्ति गोत्रसंज्ञकश्च नास्ति, उदीचां वृद्धात् अगोत्रात्, तस्मात् यदि प्रातिपदिकाधिकारः न स्यात् तदा वृद्धसंज्ञकात् सुबन्तात् अयम् अर्थः स्यात्। वृद्धसंज्ञकात् समर्थ सुबन्तात् अगोत्र प्रत्ययान्तात् फिय प्रत्ययः भवति उदीचाम् आचार्याणां मते इति अर्थः स्यात्। यदा प्रातिपदिकाधिकारः क्रियते तदा वृद्धसंज्ञक प्रातिपदिकात् अगोत्र प्रत्ययान्तात् फिय प्रत्ययः भवति उदीचाम् आचार्याणां मते इति अर्थः स्यात्। अतः तत्र कः दोषः? यदि वृद्धत्वं सुबन्ते विशेषणं स्यात् तर्हि कः दोषः? तदा उक्तम् ज्ञानां ब्राह्मणानाम् अपत्यम् इत्यत्र इदं सूत्रं प्रवर्तते। कुतः? ज्ञानाम् इत्यत्र ज्ञानाम् इति शब्दस्य प्रयोगः कृतः भाष्यकारिणा। ज्ञानां ज्ञः शब्दः वर्तते। इगुपध ज्ञा ज्ञाप्रीकिरः कः इति सूत्रेण जानातीति ज्ञः तेषां ज्ञानानां। ज्ञानानां ब्राह्मणानाम् अपत्यम्, ज्ञानानाम् इदं ब्राह्मणानाम् इत्यत्र विशेषणम्। इदं समग्रमपि सुबन्तं ज्ञानानां ब्राह्मणानाम् इति वृद्धसंज्ञकं वर्तते। कुतः? वृद्धिर्यस्याचामादिः तद्वृद्धं, यस्य समुदायस्य अचाम् आदिः वृद्धिसंज्ञकः भवति सः समुदायः वृद्धसंज्ञकः भवति। अयं समुदायः ज्ञानां ब्राह्मणानाम्, अस्य समुदायस्य आदिः अच ञकारोत्तरवर्ती आकारः वृद्धिसंज्ञकः वर्तते। अतः अयं वृद्धसंज्ञकः, अयं सुबन्त अयम् इदं सुबन्तम् इदं पदं वृद्धसंज्ञकं वर्तते। अतः वृद्धत्वात् अत्र तु फिय स्यात्, अत्र फिय स्यात् वृद्धत्वात्। ज्ञयोः ब्राह्मणयोः अपत्यम् अत्र न स्यात्। भाष्योक्तं ज्ञयोः ब्राह्मणयोः अपत्यम्। यतो हि ज्ञयोः इत्यत्र ञकारोत्तरवर्ती अकारः
वृद्धि संज्ञकः नास्ति, अतः अयं समुदायः सुबन्त समुदायः अवृद्ध संज्ञकः। यदा अस्य सूत्रस्य प्रवृत्तिः उदीचां वृद्धात् अगोत्रात्, अस्य सूत्रस्य प्रवृत्तिः तत्र वृद्ध संज्ञक स्थले भवति। यदि सुबन्तस्य विशेषणं स्यात् तर्हि अयं दोषः। प्रातिपदिक विशेषणे अयं दोषः नास्ति, यतो हि ब्राह्मण इति प्रातिपदिकं सर्वदा वृद्ध संज्ञकमेव, तस्य आदिः अच वृद्धि संज्ञकः, अयं दोषः। तथैव अवृद्धात् प्राचामवृद्धात् हीय बहुलम् इति सूत्रमस्ति, तत्रापि इयमेव आपत्तिः। ज्ञयोः ब्राह्मणयोः अपत्यम् इत्यत्र तस्य शास्त्रस्य प्रवृत्तिः स्यात्। सुबन्तस्य ज्ञयोः ब्राह्मणयोः इति सुबन्तस्य अवृद्धत्वात् ज्ञानानां ब्राह्मणानां अपत्यम् इत्यत्र प्रवृत्तिः न स्यात्, यतो हि अत्र सुबन्त इति पदं सुबन्त समुदायः न अवृद्ध संज्ञकः अपितु वृद्ध संज्ञकः। तथैव अतीव प्रसिद्ध सूत्रं वर्तते अत इ इति। अनेन सूत्रेण इ प्रत्ययः क्रियते। आवरण निमित्तक प्रत्यय विधि अदन्तात् प्रातिपदिकात् इ स्यात् अपत्ये अर्थे अपत्यादिषु अर्थे। अत्र यदि इदम् अत्र यदि अस्माभिः प्रातिपदिकाधिकारः न स्वीक्रियते तदा अत्रापि समर्थानां प्रथमादव इत्यतः समर्थस्य अधिकारः आगच्छति, प्राथम्यस्य वा आगच्छति, समर्थस्य अधिकारः आगच्छति। अथ च सूत्रार्थः कहा जायते अदन्त समर्थ सुबन्तात्, अयं सूत्रार्थः जायते यदि सुबन्तस्य विशेषणम् अस्माभिः स्वीक्रियते। अतः इति सूत्रस्य अर्थः कः भवति? अदन्त समर्थ सुबन्तात् इय प्रत्ययः स्यात्। अदन्त प्रातिपदिकात् इय प्रत्ययः भवति प्रातिपदिकाधिकार पक्षे। यदा प्रातिपदिकाधिकारः न स्यात् न भवति तदा सामर्थ्यस्य अधिकारवशात् सामर्थ्यं तत्र सुबन्तेव वर्तते इति कृत्वा तत्र परिष्कृतं कृतसन्धिकार्यत्वं परनिष्ठितत्वं वा इति कृत्वा सुबन्त विशेषणानि स्युः। सुबन्तस्य विशेषणत्वम् आगच्छति, सुबन्ते विशेषणत्वम् आगच्छति। अदन्तात् सुबन्ता समर्थ सुबन्तात् समर्थ सुबन्तात् अयमर्थः स्यात्। तेन दोषः कुत्र? दक्षस्य अपत्यम् इत्यत्र समस्या न भवति, यतो हि अयं सुबन्तः अयं दक्षस्य अपत्यम्, अत्र यः सुबन्तः वर्तते दक्षस्येति सः अदन्तः वर्तते। अत्र तु इय प्रत्ययः स्यात्, किन्तु दक्षाणाम् अत्र दोषः। अत्र सुबन्ते अदन्तत्वं नास्ति, अत्र सुबन्ते अदन्तत्वं नास्ति। दक्षयोः इत्यत्र ओकारान्तत्वं, दक्षाणाम् इत्यत्र मान्तत्वम्। अतः सुबन्त विशेषणत्व पक्षे दोषः। अतः प्रातिपदिकाधिकारः आवश्यकः। इदानीं यदि प्रातिपदिकाधिकारः न स्यात् तदा स्वर निमित्तक प्रत्यय विधौ अपि दोषः। इदमेव प्रमाणत्वेन उपन्यस्तं तत्र नागेशेन। स्वर निमित्तक प्रत्यय विधौ अपि दोषः। कुतः?